ॐ जातवेदसे सुनवाम सोममराति यदो निदः अधिवेदः स नः परिषति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वाः पोश्च पृथ्वी बहुला न उर्वी भवातोकायतनयाय शम्योः विश्वानिनो दुर्गः जातवेदस्सिन्धुन्न नावादुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां पृतनाजितकुं सहमानमुग्रमग्निहुं परमात् सदस्तात् स नः परिषति दुर्गाणि विश्वाक्षामद्देवो अधिदुरितात्यग्निः प्रत्नोषि गमीड्यो अध्वरेषु सनाच होता नव्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्वा स्वभ्यं च सौभगमाय जस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमपि सम्वसानो वैष्णवीं लोकयमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गैः प्रचोदयात्। ओम शांति शांति शांति।